अहम् रुद्रेभिः वसुभिश्च राम्यहम् मादित्यैः उत विश्वदेवैः अहम् अहम् मित्रावरुणो भा बिभर्म्यहम् इन्द्राग्नी अहमश्विनो भा अहम् अहम् सोममाहनसं बिभर्म्यहम् कष्टारमुतपूषणम् भगम् अहम् दधामि रविणम् हवीष्मते सुप्रामि यजमानय सुन्वते अहम् राष्ट्री संगमनि वसूना चिकितुषी प्रथम यज्ञानामता मा देव वदधु पुरुत्रां भूरिष्ठा तां भूरिया वेषयन्ति मया सु यो विपश्यति यः प्राणिति शृणोति उक्तम् अमन्तवो मां तौ पक्षीयन्ति श्रुति श्रुत श्रद्धिवं ते